अथ श्री महाविपरीत प्रत्यंगिरा स्तोत्र नमस्कार मंत्रः। श्री महाविपरीत प्रत्यंगिरा काल्यै नमः। पूर्वपीठिका महेश्वर उवाच शृणुदेवे महाविद्यां सर्वसिद्धिप्रदायिकां यस्याः विज्ञानमात्रेण शत्रुवर्गः लयं गतः विपरीता महाकाले सर्वभूतभयङ्करे यस्याः प्रसङ्गमात्रेण कंपते च जगत्त्रयं न च शान्तिप्रदः कोऽपि परमेशो न चैव हे देवताः प्रलयं यान्ति किं पुनर्मानवादयः पठनाद्धारणाद्देवे सृष्टिसंहारको भवेत् अविचारादिकाः सर्वे या साध्यतमः क्रियाः स्मरणेन महाकाल्याः नाशं जग्मुः सुरेश्वरे सिद्धिविद्या महाकाले परत्रेह च मोदते सप्तलक्ष महाविद्या गोपितः परमेश्वरे महाकाले महादेवे शङ्करस्येष्टदेवता यस्याः प्रसादमात्रेण परब्रह्म महेश्वरः कृत्रिमा देवी शग्नासा प्रलयाग्नि निवर्तिका त्वद्भक्तदशन्नाद्देवे कंपमानो महेश्वरः यस्य निग्रहमात्रेण पृथिवी प्रलयं गता दश विद्याः सदा ज्ञाता दश द्वार समाशिता प्राची द्वारे भुवनेशे दक्षिणे कालिका तथा नक्षत्रे पश्चिमे द्वारे उत्तरे भैरवी तथा ऐशान्यं सततं देवे प्रचण्डा चण्डिका तथा आग्नेयं बगला देवे रक्षकोणे मतंगिने धूमावते च वायव्ये अध ऊर्ध्वे च सुन्दरे सम्मुखे षोडशे देवे सदा जाग्रत् स्वरूपिणे वामभागे च देवेशे